नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चम अध्यायात् समुद्धृतः षोडशतमः श्लोकः अहमत्र पठामि। ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परम्। अतः श्लोकस्य पदच्छेदः ज्ञानेन तु तद् अज्ञानं येषां नाशितम् आत्मनः तेषाम् आदित्यवद् ज्ञानं प्रकाशयति तद् परम्। अनन्तरम् अन्वयः तु आत्मनः ज्ञानेन येषां तद् अज्ञानं नाशितं तेषां ज्ञानम् आदित्यवद् तद् परं प्रकाशयति। अन्ते श्लोकस्य सारांशश्च आत्मनः ज्ञानेन यस्य अज्ञानं नाशितं भविष्यति तस्य ज्ञानं सूर्यवद् तद् परमसत्यं प्रकाशयति इति श्लोकस्य सारांशः। धन्यवादः।